उद्वेति सुभग इत्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठऋषिः सूर्यो देवता त्रिष्टुप्छन्दः जपे विनियोगः उद्वेति सुभगो विश्वचक्षाः साधारणः सूर्यो मानुषाणाम् चक्षुर्मित्रस्य वरुणस्य देवश्चर्मे वयः समविव्यक्तमांसे उद्वेति प्रसवेता जनानाम् महान् केतुर्नवः सूर्यस्य समानम् चक्रम् पर्याविवृत्सन्नयदेतशो वहाति धूर्षु युक्तः विभ्राजामान उषसामुपस्थाद्रेभैरुदेत्यनुमद्यमानः एष मे देवः साविता चच्छन्दयः समानम् न प्रामिनाति धामा दिवो रुक्म ऊरुचक्षा उदेति दूरे अर्थस्तरणिर्भ्राजामानः नूनञ्जनाः सूर्येण प्रसूता अयन्नर्थानि कृणवन्नपांसे उदुत्यदित्यस्य सूक्तस्य मैत्रावरुणिर्वसिष्ठऋषिः सूर्यो देवता प्रगाथश्छन्दः अन्त्यापुरवुष्णिक् जपे विनियोगः उदुत्यद्दर्शतं वपुर्दिवयेति प्रतिह्वरे यदेमाशुर्वहाति देव एताशो विश्वस्मै चक्षासे अरम् शीर्ष्णः शीर्ष्णो जगातस्तस्थुषस्पतिम् समया विश्वमारजाः सप्तस्वसारः सुविताय सूर्यम् वहन्ति हरितो रथे तच्चक्षुर्देवहीतम् शुक्रमुच्चरात् पश्येम शरदः शतम् जीवेम शरदः शतम् ॐ शान्तिः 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 नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः यन्मण्डलम् दीप्तिकरम् विशालम् रत्नप्रभम् तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणम् च आन्त्रमालाधरम् शङ्खम् चक्राब्जायुधधारिणम् श्रीनरसिंहम् महावीरम् नमामीर्णमुक्तये आश्चर्यमेतदभिवीक्षितु कामयेशः राज्ञा सहैव निरगात् प्रथितः प्रभावः क्षेत्रम् च कूटमतिसुन्दरमापसद्यः श्रीनारसिंह जगतः कुरु सुप्रभातम् सज्जन साधु पूಜೆಯ ವೇಳೆಗೆ ಮಜ್ಜಿಗೆಯೊಳಗಿನ ಬೆಣ್ಣೆಯಂತೆ ಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ ಬಾರಮ್ಮ यत्सर्वपापक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् व्याधिविनाशदक्षम् यदृग्यजुस्सामसु सम्प्रगीतम् प्रकाशितम् येन च भूर्भुवः स्वः पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् सर्वजनैश्च पूजितम्
ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकालाद्यमनादिरूपम् पुनातु माम् तत्सविदुर्वरेण्यम् यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरम् जनानाम् यत्कालकल्पक्षयकारणम् च पुनातु माम् तत्सविदुर्वरेण्यम्।